स्वस्ति वाचनं कुर्याद्हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रकादशवा मारुतः कृष्णे मातरः शुभञ्जावानो वेदते खो जगमायः अग्ने जौहा मानवः सूरचक्षसो विश्वेनो देवा अवसागमन्नेह मदरं कर्णेभिः शृणुयाम देवा भद्रं पश्ये गुंसस्तनो भर्भ्यसे महिदे महितं जदयोः शतमेन्नु शरदो अन्तिदेवा जतरा नश्चकरा जरशन्तनो नाम्ना पुतरासो जतरा पितरो भवन्ति मानो मध्यारेरेकका युर्गन्तोः आदितर्जो आदितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पञ्चजना आदितर्जातमादितर्जनितवां द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समेहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः गणानां त्वा गणपतिगं हवामहे प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम अहमजानि गर्भधाम त्वमजासि गर्भधाम अम्बे अम्बिकें बालिके नमानयति कश्चन सशस्तस्वकः स्वभद्रिकां